श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 64तमः सर्गः। आख्याता गृध्रराजेन समुत्प्लुत्य प्लवङ्गमाः सङ्गताः प्रीतिसंयुक्ताः विनेदुः सिंहविक्रमाः। सम्पातेर्वचनं श्रुत्वा हरयो रावणक्षयं हृष्टाः सागरमाजग्मुः सीतादर्शनकाङ्क्षिणः। अभिगम्य तु तं देशं ददृशुः भीमविक्रमाः कृत्स्नं लोकस्य महतः प्रतिबिम्बमिव स्थितम्। दक्षिणस्य समुद्रस्य समासाद्योत्तरां दिशं संनिवेशं ततश्चक्रुः हरिवीरा महाबलाः। सत्वैर्महद्भिः विकृतैः क्रीडद्भिः विविधैर्जले व्यत्यस्तैः सुमहाकायैः ऊर्मिभिश्च समाकुलम्। प्रसुप्तमिव चान्यत्र क्रीडन्तमिव चान्यतः क्वचित् पर्वतमात्रैश्च जलराशिभिरावृतम् संकुलं दानवेन्द्रैश्च पातालतलवासिभिः। रोमहर्षकरं दृष्ट्वा विषेदुः कपिकुञ्जराः। आकाशमिव दुष्पारं सागरं प्रेक्ष्य वानराः विषेदुः सहिताः सर्वे कथं कार्यमिति ब्रुवन्। विषण्णां वाहिनीं दृष्ट्वा सागरस्य निरीक्षणात् आश्वासयामास हरीन् भयार्तान् हरिसत्तमः। तान् विषादेन महता विषण्णान् वानरर्षभान् उवाच मतिमान् काले वालिसूनुः महाबलः। न विषादे मनः कार्यं विषादो दोषवत्तरः विषादो हन्ति पुरुषं बालं क्रुद्ध इवोरगः। यो विषादं प्रसहते विक्रमे समुपस्थिते तेजसा तस्य हीनस्य पुरुषार्थो न सिद्ध्यति। तस्यां रात्रौ व्यतीतायाम् अंगदो वानरैः सह हरिवृद्धैः समागम्य पुनर्मन्त्रममन्त्रयत्। सा वानराणां ध्वजिनी परिवार्याङ्गदं बभौ वासवं परिवार्येव मरुतां वाहिनी स्थितम्। कोऽन्यस्तां वानरीं सेनां शक्तः स्तम्भयितुं भवेत् अन्यत्र वालितनयात् अन्यत्र च हनूमतः। ततस्तान् हरिवृद्धांश्च तच्च सैन्यमरिन्दमः अनुमान्याङ्गदः श्रीमान् वाक्यमर्थवदब्रवीत्। कैदानीं महातेजाः लङ्घयिष्यति सागरम् कः करिष्यति सुग्रीवम् सत्यसन्धमरिन्दमम्।
को वीरो योजनशतं लङ्घयेत प्लवङ्गमः इमांश्च यूथपान् सर्वान् मोचयेत महाभयात् कस्य प्रसादात् दारांश्च पुत्रांश्चैव गृहाणि च इतो निवृत्ताः पश्येम सिद्धार्थाः सुखिनो वयम् कस्य प्रसादाद् रामं च लक्ष्मणं च महाबलम् अभिगच्छेम संहृष्टाः सुग्रीवं च वनौकसम् यदि कश्चित् समर्थो वः सागरप्लवने हरिः स ददात्विहनः शीघ्रं पुण्यामभयदक्षिणाम् अंगदस्य वचः श्रुत्वा न कश्चित् किञ्चिदब्रवीत् स्तिमितेनाभवत् सर्वा सा तत्र हरिवाहिनी पुनरेवाङ्गदः प्राह तान् हरीन् हरिसत्तमः सर्वे बलवतां श्रेष्ठाः भवन्तो दृढविक्रमाः व्यपदेशकुले जाताः पूजिताश्चाप्यभीक्ष्णशः न हि वो गमने सङ्गः कदाचित् कस्यचित् भवेत् ब्रुवध्वं यस्य या शक्तिः प्लवने प्लवगर्षभाः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 64तमः सर्गः।